हरे कृष्ण श्रीगोपगोकुलविवर्तननन्दसोनो राधापते व्रज जनार्तिहरावतारा मित्रात्मजातटविहरणदीनबन्धो दामोदराच्युत विभो मद श्रीराधिकारमण माधव गोकुलीन्द्रसूनो याधोत्तमा श्रीश्रीनिवासपुरुषोत्तम विश्व ल्लभा वंशोद्भटालय हरेखिललोकनाता मधुसूदन विश्वनाता विश्वेश गोकुलपते मम देहि दास्यम् रासोत्सवप्रियबला शोरमूर्ते सर्वेषां मङ्गलतनो मम देहि दास्यम् सद्धर्मपालगरुडासन या यदु गोपीजनप्रियतमक्रियैकलभ्या राधावरप्रियवरेण्यशरण्यनाता आश्चर्यबालवरदेश्वरपूर्णकामा विद्वत्तमाश्रयप्रभो मम देहि दास तीर्थकीर्ते विश्वैकवन्द्यकरुणार्णवतीर्थपादा सर्वज्ञ सर्ववरदाश्रयकल्पवृक्षा नारायणाखिलगुरो मम देहि दास्यम् वृन्दावनेश्वर मनोज्ञवेशा वंशी विभूषितकराम्बुजपद्मनेत्रा विश्वेश केशव व्रजोत्सव पाण्डव शृण्वताम् भक्तानां च प्रियं हरेश्च नितरां य वै पठेत् पावनम् तस्या सौव्रजराजसूनुरतुलां भक्तिं स्वपदाम्बुजे सत्सेव्य प्रददाति गोकुलपति श्रीराधिका ద్వల్లభాచార్య విరచితం శ్రీకృష్ణాష్టకం సంపూర్ణం నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి నా ఛానల్ గ్రోత్కి సపోర్ట్ చేయండి ఓం శ్రీకృష్ణయన మహాని కామెంట్ చేయండి